शुद्धोदकेन स्तवयामि वस्त्रार्थं पुष्पाणि समर्पयामि गोवेदार्थं पुष्पाणि समर्पयामि आभरणार्थं पुष्पाणि समर्पयामि दिव्यवर्णितां साधयामि अक्षरान् समर्पयामि ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः एकन्नकाय नमः कुम्भोदराय नमः विकटाय नमः विठ्ठलाय नमः सोमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः ज्ञाननाय नमः वक्रधराय नमः सर्वसिद्धप्रदायकाय नमः महागणपतये नमः नामपूजां समर्पयामि दशाङ्गं गुग्गुलोपेतं सुगन्धं च मनोहरम् आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूरसिधूर्ध्वधूर्पन्दं धूर्पतञ्जोऽस्मान् धूर्पतितं धूर्भजं भजं धूर्वामस्तं देवानामसि धूरस्य सिधूर्धूरसिधूर्ध्वधूर्पसिधूर्धूरसिधूर्वा सिधूर्वधूर्वास्य सिधूर्वधूर्पन्दं धूर्वन्दं धूर्वास्य सिधूर्वधूर्पन्दं धूर्वधूर्वन्दं धूर्वन्दं धूर्वधूर्वधूर्वन्दं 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 धूर्वा धूर्वन्दं धूर्वधूर्वधूर्वन्दं धूर्वन्दं धूर्वदन्दं धूर्वधूर्वन्दं धूर्वन्दं धूर्वदां धूर्वदन्दं धूर्वधूर्वदञ्जोयस्तं धूर्वधूर्वदञ्जः तञ्जोयस्तन्दयोस्मानस्मानयस्तन्दयोस्मान योस्मानस्मान योस्मान धूर्वधूर्वत्यस्मान योस्मान धूर्वति अस्मान धूर्वति धूर्वत्यस्मान अस्मान धूर्वति तन्दं धूर्वत्यस्मान अस्मान धूर्वति धीमहि तन्नः प्रचोदयात् ॐ गणानां त्वा गणानां त्वा गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिगो हवामहे गणपतिं त्वा गणपतिगो हवामहे गणपतिगो हवामहे गणपतिं हवामहे कविं कविगो हवामहे गणपतिगो हवामहे कविं गणपतिमिति गणापतिं हवामहे कविं कविगो हवामहे कविं कवीनां कविगो हवामहे कविं कवीनां कवीनामपमश्रवस्तमं कवीनां कविं कवीनामपमश्रवस्तमं कवीनामपमश्रवस्तमं उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणः ज्येष्ठराजविज्येष्ठा राजं ब्रह्मणस्पदे पदे ब्रह्मणस्पदे ब्रह्मणस्पदे पदे ब्रह्मणस्पदापदे ब्रह्मणस्पदा पदापदे पदानो नापदे पदानः आनो नानशृण्वन् शृण्वन्नोतिभिः सीदा सीदसादनगुं सादनगुं सीदसादनम्